षष्ठोऽध्यायः तत प्राचेतसोऽसिक्न्याम् अनुनीतः स्वयं भुवा षष्टिम् सञ्चनयामासे दुहितृपितृवत्सलाः दशधर्माय काजेम् दोः द्विषत्रिणव दत्तवान् भूताङ्गिरकृशाश्वेभ्यो द्वे द्वे तार्क्ष्याय चापराः नामधेयान्यमूषान् त्वम् सापत्यानाम् च मे शृणु यासाम् प्रसूतिप्रसवीः लोका आपूरितास्त्रयः भाणुल्लन्धा कगुज्जामिः विश्वासाध्या मरुद्वती वसुर्मुहूर्ता सङ्कल्पा धर्मपत्न्यः सुतान् शृणु भानोस्तु देवऋषभः इन्द्रसेनः पतो ऋषे विद्योद आसीच्छम् लम्बाजः ततश्चे स्तनयित्नवः कघुगः सङ्गटस्तस्य कीकटम् तनयो यतः भुवो दुर्गाणि जामेयः स्वर्गो नन्दिः पतो भवत् विश्वे देवास्तु विश्वाजा अप्रजांस्तान् प्रतक्षते साध्यो गणस्तु साध्याय अर्थसिद्धिस्तु तत्सुतः मरुत्वांश जयन्तश्चे मरुत्वत्याम् दभोवदुः जयन्तो वासुदेवांश उपेन्द्र इतियम् विदुः महूर्तिका देवगणा मुहूर्तायाश्च जज्ञिरे ये वै फलम् प्रगच्छन्ति भूतानाम् स्वस्य कालजम् सङ्कल्पाजापसङ्कल्पः कामः सङ्कल्पजस्मृतः वसवोष्टो वसोपुत्रस्तेषाम् नामानि मे शृणु द्रोणः प्राणो ध्रुवो अर्कोऽग्निः दोषो वसुर्विभावसुः द्रोणस्याभिमते पत्न्या हर्षशोकभयादयः प्राणस्योर्जस्वती भार्या सह आजुः पुरोजवः ध्रुवस्य भार्या धरणिः असूत विविधा पुरः अर्कस्य वासना भार्या पुत्रः पर्षादय स्मृताः अग्निर्भार्या वसोर्धारा पुत्रा द्रविणकादयः स्कन्दश्च कृत्या पुत्रः वे ये वैशा विशाखादयस्ततः दोषस्य दोषत्वशर्वरीपुत्रः शिशुमारो हरे कलाः वसुराङ्गिरसीपुत्रः विश्वकर्मा कृतीपतिः ततो गोमनश्चाक्षुषो भूति विश्वे साध्या मनोसुताः विभावसोरसुतोषाव्युष्टम् रोचिडमातमम् पञ्चयामोऽथे भूतानि येन चाग्रतिकर्मसु सरूपासूतभूतस्ये भार्या रुद्रांश्चे कोटिशः रैवतोजो भवो भीमः वामौग्रो वृषाकपिः अदेकपादहिर्बुध्नयो बहुरूपो महानिधि रुद्रस्य पार्षदाश्चान्ये घोराभूतविनायकाः प्रजापतेरङ्गिरसः स्वधा पत्नी पितृणथे अथर्वाङ्गिरसं वेतपुत्रत्वे चाकरोत्सती कृशाश्वोऽर्चिषि भार्यायां धूम्रकेशमतीजनत् दिष्ट्यायां देवशिरो दिष्ट्याया दिषणायां देवशिरो देवलं वजुनं मनुं तार्क्ष्यस्य विनता कद्रुः पतङ्गी यामिनीति च पतङ्ग्या पतङ्ग्यसूदपदगान् यामिनी शलभानथे सुवर्णासूदगरुडं साक्षात् यज्ञेशवाहनं सर्वसूर्यसूतम् अनूनुञ्चे कद्रुर्नागाननेकसः कृत्तिकादीनि नक्षत्राणीं दो पत्न्यस्तु भारत दक्षशापात् सोनपत्यस्तासु यक्ष्मग्रहार्दितः पुनः प्रसाद्वितम् सोमः कलालेभे क्षयेजिताः शृणुनामानि लोकानाम् मातॄणाम् शङ्कराणि च अथ कश्यपपत्नीनाम् यत्प्रसूतमिदम् जगत् अदितिर्दितिर्दनुः काष्ठा अरिष्टा सुरसा इल मुनिक्रोधवशा तान्द्रा सुरभिः सरमा तिमिः तिमिर्यादोगणा आसन्ने स्वापदागा सरमा सुताः सुरभिः महिषागामः ये चान्ये विषभा नृपे ताम्राजा श्वेन शेनगृध्राजाः गृध्राद्याः मुनेरप्सरसं गणाः दन्तशूकादिकः सर्पा राजन् क्रोधवशात्मजाः इलायाः भूरुघाः सर्वे यातुधानाश्च सौरसाः अरिष्टायाश्च गन्धर्वाः काष्ठाया विषवेतराः सुतादनोरेकषष्टिस्तेषाम् प्राधानिकान् शृणु दिमूर्धा शन्दरोरिष्टः हयग्रीवो विभावसुः अजोमुखः सङ्कुचितः सर्भानुः कपिलोरुणः पुलोमा वृषपर्वाचे एकचक्रो अनुदापनः धूम्रकेशो विरूपाक्षो विप्रचित्तिश्च दुर्जयः गाः स्वर्भानुः सुप्रभाम् कन्यामुवाह नमुचिखिलेगे वृषपर्वणस्तु सर्मिष्ठाम् ययातिर्नाघुषो बलि वैश्वानरसुतायाश्चेचतस्रश्चारुदर्शनाः उपदानवी खयशिरा पुलोमा कालका तथा उपदानवीम् हिरण्याक्षः क्रतुर्खयशिराम् नृपे पुलोमा कालकाञ्च द्वे वैश्वानरसुतेतुकः
उपजेमेत भगवान् कश्यपो ब्रह्मचेतसः ब्रह्मचोदितः पौलोमा कालगेयाश्च दानवा युद्धशालिनः तयोः षष्टिजगस्राणि यद्यघ्नांस्ते पितुः पिता जघान स्वर्गतो राजन् यज इन्द्रप्रियङ्करः विप्रचेत्य सिंहिकायां पतं चैकमधीजनति राहुज्येष्ठं केप सुतं गृहत्वं च उपागतः अथात श्रुजितां वंशो यो दितेः अनुपूर्वजः यत्र नारायणो देवः स्वां सेनावतरद्विभुः दिवस्वानर्यमा पूषा त्वष्टात सविताभगः धाता विधाता वरुणः मित्रः शक्रः उरुक्रमः दिवस्वतः श्राद्धदेवं संज्ञासोजितवी मनुं मिथुनं च महाभागा यवं देवं यवीं वधा सैव भूत्वाद बडपाना सत्यो सुषवे भुवि छायाचनैश्चरं लेभे सावर्णीं च मनुं ततः कन्याञ्च तपतिव्या वै वव्रेगे संवरणं पतिं अर्यमणो मातृकापत्नी तयोश्चर्षणय सुताः यत्र वै मानुषी जातिः ब्रह्मणा चोपगम्पिता पूषानपत्यपिष्टादो भग्नदन्तोगो अभवत् पुरा योऽसौ दक्षायै कुपितं जघासेगे विवृतद्विजः त्वष्टुर्दैत्यानुजा भार्या रचना नाम कन्यका सन्निवेशस्तजोर्जज्ञे विश्वरूपश्च वीर्यवान् तं वव्रिरे सुरगणः स्वस्त्रियं द्विषतामपि विमतेन परित्यक्ता गुरुणा गिरसेन यत् श्रीहरये नमः।